ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ ह्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ ह्रियं श्रियं
अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम्
सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयं ॐ श्रियं श्रियं अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयं ॐ श्रियं श्रियं अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयं ॐ श्रियं श्रियं अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयं ॐ श्रियं श्रियं अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयं ॐ श्रियं श्रियं अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयं ॐ श्रियं श्रियं अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयं ॐ श्रियं श्रियं अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयं ॐ श्रियं श्रियं अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयं ॐ श्रियं श्रियं अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयं ॐ श्रियं श्रियं अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं
सोऽयं जयं जयम् उत्पन्नं जयम् ॐ श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् ॐ श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् ॐ श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् ॐ श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् ॐ श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् ॐ श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् ॐ श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् ॐ श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् ॐ श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् ॐ श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम्
उत्पन्नं जयम् ॐ ह्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् ॐ ह्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम्
सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सूयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रियम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं
सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्तु सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम्
उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम् उवं श्रियं श्रेयम् अरिहन्त सर्वज्ञम् सिद्धिसिद्धं भुवं जयं सोऽयं जयं जयम् उत्पन्नं जयम्
ॐ श्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ श्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ श्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ श्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ श्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ श्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ श्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं जयं जयं उत्पन्नं जयम् ॐ श्रियं श्रियं अरिहन्त सर्वज्ञं सिद्धिसिद्धं भुवं जयं सूयं